भगिनी प्रार्थनां करोति वा? ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ श्री गुरुभ्यो नमः। हरिः ओम्। रघुवंश महाकाव्यस्य द्वितीयसर्गस्य केचन श्लोकान् वयं पठन्तः स्मः। एकवारं तेषां पुनरावर्तनं कृत्वा अग्रिमश्लोकद्वयं पश्यामः। मनोरमा भगिनी। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। परमेश्वरः पार्वती च वाग और अर्थौ इव सर्वदा संपृक्तौ स्तः। तं वाग अर्थावगमनार्थम् अहं वन्दे यः समस्तलोकस्य माता च पिता स्तः। अस्तु। अथ प्रजानामतिभप्रभाते जाया प्रतिग्राहितगन्धमाल्यां वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनुं ऋषेर्ममोच। प्रातःकाले दिलीपस्य पत्नी सुदक्षिणा धेनुं गन्धं च माल्यां गन्धमाल्यादिभिः तस्याः पूजां कृतवती। तदनन्तरं तस्य वत्सः दुग्धं पीतः। तदनन्तरं बद्धः च। तदनन्तरं राजा दिलीपः नन्दिनीं अरण्यं गन्तुं मोचितवान्। जया भगिनी अग्रिमश्लोकद्वयम्। तस्याखुरन्यासपवित्रपांसुम् अपांसुलानां धुरिकीर्तनीया मार्गं मनुष्येश्वर धर्मपत्नी श्रुतेरिवार्धस्मृतिरन्वगच्छत्। सुदक्षिणा पतिव्रता समूहे अग्रे आसीत्। दिलीपस्य पत्नी सुदक्षिणा पतिव्रता समूह अग्रे आसीत्। नन्दिन्याः कुरैः पवित्रधूलिः
मार्गे नन्दिन्या मार्गे अनुसृतवती सुदक्षिणा अनुसृतवती यथा श्रुतिं यथा स्मृतिः यथा अनुगच्छति तथा यथा वेदयुक्तं तदा अनुसृतवती अग्रिमश्लोकः आस्वादवद्भिः कवलैस्तृणानां कण्डूयनैदर्शनिवारणैश्च अव्याहतैस्वैरगतैः तस्य सम्राट् समाराधना तत्परोऽभूत् okay. So Raja Dilipah धेनुं अरण्यमार्गे धेनुं नीत्वा अरण्यं गतवान् धेनवे तृणानि ददाति दिलीपः धेनुं तृणानि ददाति तानि तृणानि बहु रुचिकरं तृणानां दत्तवान् दिलीपः कथं तस्याः सेवां कृतवान् इत्युक्ते रुचिकर तृणानि दत्वा कण्डूयनं कृत्वा दंशनिवारणं वनमक्षिकाणां निवारणं कृत्वा सेवां करोति नन्दिन्याः सेवां करोति सा तस्याः मार्गस्य अनुरोधं न कृत्वा इत्युक्ते सा स्वेच्छया यत्र कुत्रापि गन्तुम् इच्छति तस्याः अनुसरणं कृत्वा एतादृशरीत्या सम्राट् दिलीपः सेवायाः समाराधनम् इव व्रतमिव आचरणं करोति should do it fast. This is every week we are doing, no? So it should not take much time. Saraswati Mahodaye, Shlokadvayam. मरुत्प्रयुक्ताश्च मरुत्सखाभं तमर्च्यमारादिभिवर्तमानम् माराधभिवर्तमानम् अवाकिरन् बाललता प्रसूनैः आचारलाजैरिव पौरकन्याः यदा दिलीपः अरण्यमार्गे गतवान् तदा पार्श्वे स्थित लताः पुष्पाणि अवकिरन्त्यः यदा दिलीपः नगरे बहिः आगच्छति तदा नगर्याः कन्याः दिलीपस्य स्वागतम् आचारलाजैः दिलीपस्य स्वागतम् आचार सम्प्रदायलाजैः अवकिरन्त्यः कुर्वन्त्यः वने अपि एवमेव लताः कुर्वन्ति
इत्थं व्रतं धारयत प्रजार्तं समं महिष्या महनीयकीर्तेः सप्तव्युति गुणानि तस्य दिनानि दीनोद्धरणोचितस्य एवमेव दिलीपस्य पत्नी नन्दिन्याः सेवां कुरुतः एकविंशतिदिनानि गतानि. मनोरमा भगिनी श्लोकद्वयम्. अन्ये दुरात्मानुचरस्य भावं जिज्ञासमाना मुनिहो मधेनुः गङ्गाप्रपातान्तविरूढशष्पं गौरी गुरोर्गह्वरमाविवेश. 22 दिने तस्याः सेवाम् अनुचरन्तस्य दिलीपस्य परीक्षां कर्तुम् इच्छवती नन्दिनी गङ्गायाः जलपातस्य अन्ते वर्धमानैः तृणैः तृणैः युक्तं गौर्याः जनकस्य हिमालयस्य गुहां प्राविशत्. ततो मृगेन्द्रस्य मृगेन्द्रगामी वधाय वध्यस्य शरं शरण्यः जाताभिषङ्गो नृपतिर्निषङ्गात् उद्धर्तुमैच्छत् प्रसवोद्धृतारिः. अनन्तरं यदा दिलीपः सिंहेन धेनुं गृहीत्वा दृष्टवान् तस्य अपमानः जातः. सः शत्रूणां विनाशने समर्थः, तस्य शरणे आगतानां रक्षणे अपि समर्थः. सिंहं दृष्ट्वा तत्क्षणम् एव तं मारितुं तूणीरात् बाणं स्वीकर्तुम् इष्टवान्. Use your own words. These are my own words, but I had written, but since you are insisting on speed, I am reading. Otherwise, I can say it, no problem. अस्तु. अग्रे जया भगिनी. Fifth lesson. तमार्य गृह्यं निगृहीतधेनुः. तमार्य गुह्यं निगृहीतधेनुः मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितमात्मवृत्तौ सिंहोरुसत्त्वं निजगाद सिंहः. So in the fight, okay. दिलीपस्य बाहुः स्तम्भः अभवत्. And he forgot I think he was like surprised, means like vismrutavan, like vismay, and I don't know how to say that. What did he forget? No, he was like a confused type of state. He did not forget actually. It's not Vismayam. Vismayam means like surprised or confused. Surprised. Sorry, because he was Vismayan. He was surprised actually. Saha atmavruttau vismitah. Oh, how did this happen to me? He forgot. Yeah, he was like surprised. Like, why am I? Like, why is it happening? And, yeah. So what simhasya vachanani shrutva vismayan. No. Already he was taken by surprise with
his bahu getting stuck there, and Yes. also lion appearing there. It means his attention Appearance was a bit distracted. distracted. So these two things made him it was Surprised. a surprise for him. Surprised, So smile. this Simha made him much more Much more additional surprise. additional surprise, yes. Surprise. By Right. talking in human voice. That Vachanani. Manushya Vacha. Agree. Okay. कैलासगौरं वृषमानरक्षोः पादार्पणा ग्रह भूतपुष्पं पृष्ठम् अवेहि मां किङ्करमष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम्. So सिंहस्य वचनानि तस्य नाम कुम्भोदरः शिवस्य सेवकः इति उक्तं. शिवस्य सेवसी इति उक्तं, किङ्करम् इति उक्तं. And निकुम्भस्य मित्रम् अपि इति उक्तं. निकुम्भस्य मित्रं तस्य नाम कुम्भोदर, निकुम्भस्य मित्रम् इति उक्तं. Also I forget. पादार्पण शिवस्य पादसेवनं करोति इति अपि उक्तवान्, सिंहः उक्तवान्, कुम्भोदरः. तत्र कैलासगौरः इत्युक्ते नन्दी. कैलासगौरं वृषं कैलासमिव white as कैलासपर्वतः तादृश नन्दी. तस्य आरोहणं करोति ईश्वरः. तत्समये कुम्भोदरस्य पृष्ठभागे पादं न्यस्यति. तदनन्तरं नन्दिम् आरोहति. अतः कुम्भोदरस्य पृष्ठभागं पवित्रीकृतम् इति वदति. अग्रे सरस्वती भगिनी. कण्डूयमानेन न श्रूयते भगिनी. सारी म्यूट् मध्ये क्षम्यतां. कण्डूयमानेन कटं कदाचित् वन्यद्वीपोन्मथिता त्वगस्य अतैनमद्रेस्तत्तनया शुशोच सेनान्यमालीडमिवासुरास्त्रैः. कटं कदाचित् सिंहः वदति, दिलीपं वदति, एकदा वनगजः एतद् वृक्षस्य उपरि कण्टूयनं करोति. अतः वृक्षस्य त्वक् त्यजति. तद्दृष्ट्वा पार्वती अति दुःखिता अभवत्. यथा षण्मुखः असुरैः बाणैः शतः तदेव तदा कथं तस्याः दुःखम् अभवत् तादृशमेव अत्रापि तस्याः दुःखम् अभवत् इति.
अग्रिमश्लोकः। सत्वं निवर्तस्व विहाय लज्जां गुरोर्भवान् दर्शित शिष्यभक्तिः क्षत्रेण रक्ष्यं यदशक्य रक्ष्यं न तद्यशस्त्रभृतां क्षिणोति। सिंहं दिलीपं वदति, भवान् क्षत्र बाणपात्रात् बाणं त्यक्तुं न शक्नोति, अतः कः अपि वीरः न अत्र किम् इत्युक्ते he was saying like don't ईश्वरेण अत्र ईश्वरेण अहं स्थापितः, अतः भवतः हस्ते किमपि नास्ति। भवान् यत्किमपि प्रयत्नं करोति मां हन्तुं न शक्नोति। अतः अत्र शस्त्रेण रक्ष्यं यत् अशक्यरक्ष्यं तत्र भवतः यशः न क्षिणोति। अतः पुनः भवान् गुरोः विषये शिष्यभक्तिं दर्शितवान् अपि, अतः त्वं निवर्तस्व। Yeah, that's what I want. I was trying to say that since he's unable to take the banam from his patram, then even anybody in that position will not be able to do anything. So that's what I was trying to say. I couldn't make the sentence. Agree. Manorama Bhagini. Sattvam madiyena sharirvrittim देहेन निवर्तयितुं प्रसीद दिनावसानोत्सुकबालवत्सा विसृज्यतां धेनुरियं महर्षेः। दिलीपः वदति सिंहम् उद्दिश्य, त्वं बुभुक्षा शान्तिं शमनार्थं मम देहं भुङ्क्ष्व धेनोः वत्सः बालः सः मातुः प्रतीक्षां करोति, अतः धेनुं मुमोच त्यजतु इति। अथान्धकारं गिरिगह्वराणां दंष्ट्रामयूकैः शकलानि कुर्वन् भूयः सः भूतेश्वरपार्श्ववर्ती किञ्चिद्बिहस्यार्तिं बभाषे। तच्छ्रुत्वा सिंहः किञ्चित् हसितवान्, मन्दहासं कृतवान्। तस्य मन्दहासेन मयूखैः दन्तकिरणैः गुहाणां अन्धकारं चूरी अभवत्। सिंहः राजा दिलीपम् उद्दिश्य इतोपि किञ्चित् वदति, किञ्चित् वदति। जया भगिनी। एकातपत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहु
बहु आतुमिच्छन् विचारमूढः प्रतिभासि मे त्वम्. So Simha Dilipam avadat tam vicharamudaha राज्यं शरीरं सम्पत् प्रभुत्वं सर्वमपि त्यक्तुम् इच्छसि. What is it? Like केवलम् अल्पकारणं for the small reason. केवलम् अल्पकारणात् राज्यं शरीरं प्रभुत्वम् अपि सर्वं त्यक्तुम् इच्छसि. सिंहः विचारमूढः विचारमूढः. अग्रिमश्लोकः. भूतानुकम्पा तव चेदियं गोः एका भवत्स्वमिति मती त्वदन्ते जीवन् पुनः शश्वत् उपप्लवेभ्यः प्रजानाथ पितेव पासि. Actually, I didn't prepare this more. I didn't prepare for this one. अस्तु सरस्वती भगिनी. भूतानुकम्पा तव चेदियं गोः एका भवा सिंहः दिलीपम् उद्दिश्य वदति, भवान् धेनोः कारणात् सर्वं त्यजति, एकमेव धेनुः रक्षणार्थं प्रजानां रक्षणं त्यजति. Dilipa is saying, बुभुक्षायाः मां खादतु धेनुः त्यजतु इति वदति खलु. So सिंहः वदति, जीव भवान् if you are alive, यदि भवान् जीवितः अस्ति तदा प्रजानां रक्षणं कर्तुं शक्नोति. बहुकालं प्रजानां पालयितुं शक्नोति. एकमेव धेनुः भवान् जीवनं न त्यजतु. Agree. I will read from the book because of the low light here. निशम्य देवानुचरस्य वाचं मनुष्यदेव पुनरप्युवाच देन्वा तदत्यासितकातराक्ष्या निरीक्षमाणाः सुतरां दयालुः. सिंहस्य वचनं श्रुत्वा राजा दिलीपः मनुष्येश देवः, रैट्, नृपः और राजा दिलीपः पुनः उक्तवान्, धेनुः त्यजतु. तत्र धेनोः नन्दिन्याः वत्साः निरीक्षणं करोति. वत्सस्य विषयं किमपि नास्ति किल तत्र. शरीरं समर्पितवान्, दिलीपस्य शरीरं समर्पितवान्. निरीक्षमाणाः सुतरां दयालु. सः राजा धेन्वा
निरीक्ष्यमाणः कीदृशी धेन्वा इत्युक्ते अध्यासितकातर सो वित् एङ्ग्सैटि एषः किं करोति मां त्यजति वा पोषयति एवं चिन्तयति धेनु पश्यति खलु दिलीपः now I remember. So what you people have to do is meet every week, at least once a week, and practice these shlokas. Like the way we are doing this revision, no? If you do it like that, then it becomes easier. I have to say सेयं स्वदेहार्पण निष्क्रयेण न्याया मया मोचयितुं भवतः न स्याद्विहता तवैवं not I didn't get it. Can you read it? Manorama Bhagini. तेयं स्वदेहार्पण निष्क्रयेण न्याय्या मया मोचयितुं भवत्तः न पारणा स्याद्विहता तवेवं भवेदलुप्तश्च मुनेः क्रियार्थः. दिलीपः वदति मम देहस्य अर्पणेन धेन्वाः देहं त्यजतु अतः तस्य तव पारणा अपि मुनेः होमकार्यमपि न बाधां मुनेः कार्यकार्यमपि न बाधां भवति और तव पारणा अपि अवरुद्धः न भवति तदर्थम्. तथेति मामुक्तवते दिलीपः सद्य प्रतिष्ठम्भ विमुक्तबाहुः स न्यस्तशस्त्रो हरये स्वदेहम् उपानयत्पिण्डमिवामिषस्य. तच्छ्रुत्वा सिंहः तथा इति वदति. तत्क्षणमेव दिलीपस्य बन्धबाहुः अपि विमुक्तं प्राप्स्यति. प्राप्तवान्. विमुक्तः. ओके, बाहुः विमुक्तः. दिलीपः शस्त्रं त्यक्त्वा स्वदेहं मांसस्य पिण्डम् इव सिंहाय अर्पयति. अग्रे जया भगिनी. जया भगिनी. Which one is it? तस्मिन् क्षणे पालयितु तस्मिन् क्षणे पालयतु प्रजानाम् उत्पश्यत सिंह निपातमग्रम् अवाङ्मुखस्योपरि पुष्पवृष्टिः पपात विद्याधरहस्तु मुक्ता. तत्समये तत्समये
पुष्पवृष्टिः अभवत्. So when Dilipa दिलीपः अधोमुखः भूत्वा सिंहस्य पुरतः तिष्ठति, उपविशति तत्समये सः सिंह उग्र आक्रमणं निरीक्ष्य उपविशति तत्र, किन्तु तत्र विद्याधरहस्तमुक्ता पुष्पवृष्टिः अभवत् इति। अत्र विद्याधरहस्तमुक्ता इति गतकक्ष्यायां तत्र तृतीया तत्पुरुषः वा पञ्चमी तत्पुरुषः वा इति चर्चा अभवत् किल। तत्र कथम् इत्युक्ते अहं बहु व्याख्यानानि दृष्टवती। सर्वत्र तृतीया तत्पुरुषमेव स्वीकृतम् इत्युक्ते प्रायः कविः एवमेव तस्य आशयः अस्ति, कवेः आशयः तृतीया तत्पुरुषायाम् एव अस्ति इति भाति। किन्तु अस्माकं पुस्तके पञ्चमी तत्पुरुषः इति दत्तम्, अतः द्वयमपि वक्तुं शक्यते, दोषः नास्ति। अवगतं वा? प्रतिष्ठम्भात् विमुक्तः एव साधु खलु। पञ्चमी एव साधु खलु, प्रतिष्ठम्भात् विमुक्तः। एकनिमिषम्। अत्र विद्याधरहस्तमुक्ता तदेव। भवती किं पृष्टवती? The previous one, Pratishthambha Vimukta Bahuhu. I thought it should be Panchami because Pratishthambhat Vimuktaha. Pratishthambena doesn't sound correct to me. I don't know. प्रतिष्ठम्भात् That should be Panchami. पञ्चमी वक्तुं शक्यते तत्रापि। But you have to look at the Vyakhya, what Mallinatha has said. Usually Mallinatha is the authority. Okay. Right. Okay. So there was a discussion about this Parvati Parameshwaram, first shloka, Mangala shloka, there also Parvati Parameshwaro ityasti kila. Tatra Parvati Parameshwaro ityapi vaktum shakyate iti. Ityukte Ishvaraha Vishnuhu रमेश्वरः पार्वतीपः इत्यपि वक्तुं शक्यते इति। किन्तु तत्र कालिदासः किम् इच्छति? कालिदासः शिवभक्तः, अतः पार्वती परमेश्वरौ एव जगतः पितरौ इति सः वदति इत्येव वयं चिन्तनं कर्तुं शक्नुमः। अस्तु, अग्रिमश्लोकः। उत्तिष्ठ वत्सेत्यमृतायमानं वचो निशम्योत्थितमुत्थितः सन् ददर्श राजा जननीमिव स्वां गामग्रतः प्रस्रविणीं न सिंहम्। उत्तिष्ठ वत्सेत्यमृतायमानं वचो निशम्योत्थितमुत्थितः सन् ददर्श राजा जननीमिव स्वां गामग्रतः प्रस्रविणीं न सिंहम्। अनिल महोदय, एकवारं श्लोकं पठित्वा पदच्छेदं सन्धिः वक्तुं शक्यते वा? प्रयासं करोमि महोदय।
उत्तिष्ठ वत्सेत्य मृतायमानं वचो निशम्योत्थितमुत्थितः सन् ददर्श राजा जननीमिव स्वां ग्रामगतः प्रस्रवीणीं नृसिंहम् एकवारं गाम् पुनः अग्रतः पठ तत्र गाम् ग्राम अग्रतः ओ पुनरेकवारं ग्राम पठतु। आमां महोदय। उत्तिष्ठ वत्सेत्य मृतायमानं वचो निशम्योत्थितमुत्थित सन् ददर्श राजा जननीमिव स्वां ग्रामगतः प्रस्रविणीं नृसिंहम्। तत्र पादं दृष्ट्वा स्थगयतु। आम् तत्र आम् आमां महोदय। उत्तिष्ठवत्सेत्यमृतायमानं तत्र प्रथमः पादः वचो निशम्योत्थितमुत्थितः सन् तत्र द्वितीयपादः एवं। पुनरेकवारं पठतु। उत्तिष्ठ वत्सेत्य उत्तिष्ठ वत्सेत्य मृतायमानं वचो निशम्योत्थितमुत्थितः सन् ददर्श राजा जननीमिव स्वां गामग्रत प्रस्रविणीं नृसिंहम्। तत्र it is better now, but you have to practice. If you practice, you will get it. आं महोदय। अस्तु। तत्र पदच्छेद उत्तिष्ठ वत्सेति मृतायमानं वत्सेत्य मृताय न वत्सेतु वत्सेति अमृतायमानं वत्स इति उत्तिष्ठ वत्स अड्रेसिंग इति ओके इति वत्स इति मृतायमानं वचः अमृतायमानं वचः निशम्य उत्थित मुत्थित सन् ओके निशम्य उत्थितम् उत्थितः सन् ददर्श राजा जननीम् इव स्वां गाम् अग्रतः प्रस्रविणीं नृसिंहम्। अत्र किम् अभवत्? उत्तिष्ठ वत्स इति अमृतायमानं वचः श्रुत्वा राजा उत्तिष्ठति, किन्तु तत्र पुरतः कं पश्यति? सिंहं न पश्यति, किन्तु गां प्रस्रविणीं गां पश्यति। प्रस्रविणी इत्युक्ते lot of love, how a mother addresses her child. एवं तादृशरीत्या, see always the king, he gives orders, no? Nobody goes to him with love except his family members. So here he is being addressed with a lot of love. Vatsa, Uttishtha, get up. So lovely. And Kalidasa has brought out so much of warmth with this shloka. So, Uttishtha Vatsa iti amritayamanam vachaha nishamya uthitam uthitaha san dadarsha raja jananim iva swam gam agrataha prasravinim na
सिंहम्। अत्र सन्धिः अस्ति वा? आं महोदय। हम्म, वत्स इति अत्र गुणसन्धि हम्म, वत्सेति इति अमृतायमानम् अत्र अस्ति यणसन्धि हम्म, अमृतायमानं वच अत्र अनुनासिक अनुस्वार अनुस्वारसन्धि हम्म, वचः अत्र विसर्गस्य उत्वं हम्म, निशम्य उत्थितम् अत्र अस्ति निशम्य गुणसन्धि हम्म, उत्थितम् उत्थित सन् ददर्श राजा जननीम् इव स्वाम् अत्र अस्ति अनुस्वारसन्धि स्वां ग्राम नास्ति अग्रतः प्रस्रवीण अत्र अस्ति विसर्गस्य उपद्मान्य अग्रतः प्रस्रवीण। हम्म, प्रस्रवीणीम् अत्र अनुस्वारसन्धि सिंहं that's all. सम्यक्। अग्रे सामान्यार्थः तदेव। तत्र हे वत्स उत्तिष्ठ इति वचनं श्रुत्वा चकितः राजा उत्थाय तत्र अग्रे स्थितां नन्दिनीमेव अपश्यत्, न तु सिंहम्। आम्। अग्रे अग्रे वाक्यविश्लेषणं कुर्मः। तत्र विभक्तिः वक्तव्यं। प्रथमं तु क्रियापदं। क्रियापदं ददर्श सन् अपि ददर्श अपि न सन् क्रियापदं It's not a kriya. भवति वा अत्र? ददर्श अहं न जानामि। ददर्श तु अस्ति। Adarsh is what, litlakara is it? Lit. उत्तिष्ठ उत्तिष्ठ अपि अस्ति। Sun is a Shatra Pratyaya. Huh? Sun is a Shatra Pratyaya. ओके अस्तु अस्तु। क्रियापदम is ददर्श. उत्तिष्ठ ददर्श। आम्। Dadarsh. प्रथमा विभक्ति कः ददर्श? वचः वचः राजा वचः वा? न वचः षष्ठी। Vachas, right? It's vachas. Vachah. स्थितः राजा राजा उत्थितः राजा जननी न जननीम् अस्ति। जननीम् is द्वितीय सिंहम् Simha. न सिंहम् अपि सिंहम् is द्वितीया also अस्ति। द्वितीया Ditiya. द्वितीया अस्तु। प्रथमं तत्र That's all. उत्तिष्ठ तत्र टङ्कणदोषः। प्रथमायाम् उत्थितः सन् राजा। इदानीं द्वितीया विभक्त्यां किं किम् अस्ति? सिंहं Simham. उत्तिष्ठ वत्स इति। अमृतायमानम्। अमृतायम्, इट् इस् लैक् नेक्टर्। Janani. That Janani. is a description. Janani. The love with which Nandini addresses him, it is like nectar to his ears. Oh, okay. उत्थितं उत्थितं जननीं Jananim. जननीं स्वां त्वां गां गां प्रस्रवणीं प्रस्रविणीं सिंहं। सिंहम् अत्र सम्बोधनप्रथमा वत्स। अपि अस्ति वत्स इति। द्वितीयाया अमृतायमानं वचः उत्थितं जननीं स्वां गां प्रस्रविणीं सिंहम् एतत् सर्वं। वच द्वितीया अस्ति। भवान् षष्ठी उक्तवान् किल?
अग्रे अव्ययम् एव, तत्र तृतीया चतुर्थी किमपि नास्ति. अव्ययम् इत्युक्ते इति उत्थित सन् ददर्श राजा निशम्य इव निशम्य ल्यबन्त निशम्य इव इव हम्म, अग्रतः न न सम्यक्. अग्रे आकाङ्क्षाक्रमेण महोदय, अन्वय. महोदय अग्रतः इत्युक्ते तत् पञ्चम्यादि तसिल् इत्यस्ति किल सूत्रम्. ओके. अत्र तः प्रत्ययः नास्ति, अत्र तस्सिल् अस्ति. ओके ओके. तसिल्. अस्तु. अग्रे ददर्श Dadarsh. we start with उत्तिष्ठ. उत्तिष्ठ उत्तिष्ठ. न ददर्श एव वदतु. We can start with Dadarsh. ददर्श. Because उत्तिष्ठ is addressing, so it's better you start with ददर्श. कः ददर्श? राजा ददर्श. Here he dadarsha and also na dadarsha, so both happen. सिंहं न ददर्श. Nandini Dadarsh. No, काम ददर्श, जननीं ददर्श. काम न ददर्श, सिंहं न ददर्श. So कः ददर्श is Raja Dadarsa, right? Raja. Yeah, Raja Dadarsh. Correct. So Jananim Dadarsha. Gam Sorry, Dadarsh, Jananim. right? Sorry. Jananim Jananim like iva. mother. Okay, that she's will come in saying. कीदृश. स्वा. Gam गाम ददर्श. Gam Dadarsh. Kidrishim Gam Dadarsh. कीदृशीं गाम. Yeah. प्रस्रवणीं गाम. Parasravanim. Prasravinim. पुनः Prasravinim. कीदृशीं पुनः कीदृशीं जननीमिव स्वाम्. Swam that is, jananim kim iva. eva. Then it will be kim iva. अत्र राजा तत्र सन् इत्यस्ति किल, तत् कुत्र आगच्छति? कथं भूत्वा? कीदृशः सन् इत्यपि वक्तुं शक्यते वा? आम्. उत्थितः सन्. उत्थितः सन्. तदनन्तरं कथम् आगच्छति प्रश्नः? वचः. पश्यामः वा? तत्र ददर्श अपश्यत् इति. कः ददर्श? राजा दिलीपः. तत्र कीदृशः सन् ददर्श इत्येव स्वीकुर्मः. यु केन् डू इट् कीदृशः ददर्श सन्. there is no need actually. उत्थितः सन् ददर्श इत्युक्ते ऊर्ध्वमुखः भूत्वा इति. किं कृत्वा उत्थितः इत्युक्ते निशम्य. निशम्य इत्युक्ते श्रुत्वा. किं श्रुत्वा, किं निशम्य इत्युक्ते वचः. उत्थितं वचः, उत्पन्नं वचनं श्रुत्वा ऊर्ध्वमुखः सन् दिलीपः ददर्श. अग्रे कीदृशं वचः? अमृतायमानम्. अमृतायमानं वचः, सुधासमानं. तत्र किमिति वचः? उत्तिष्ठ वत्स इति. उत्तिष्ठ वत्स इति. अमृतायमानं वचः निशम्य उत्थितः राजा दिलीप ददर्श. कां ददर्श? नन्दिनी. अत्र नन्दिनीम् इति नास्ति, अतः गाम् Gam Dadarsh. धेनुं नन्दिनीं ददर्श.
कीदृशीं गां कीदृशीं गां प्रस्रवणीं प्रस्रविणीं गां प्रस्रविणीं गाम् इत्युक्ते स्नेहेन उक्तं वचं श्रुत्वा तत्र काम् इव ददर्श इत्युक्ते जननी स्वां जननीमिव जननीम् इव जननी. स्वमातरम् इव. Maybe he's in his childhood, his mother must have addressed him like this. means And later on, Swamatra means like own mother. own mother. yes So later years, he was such a powerful king, there was nobody to address him like this. So now he is so happy to listen to those words, Uddishtha, Vatsa. And then they have related that milk or the prasravin, so the milk is oozing out of the breast, right? So it is like mother, when the mother sees her child, it automatically comes same Automatically thing. it oozes. Putra dadarsha, where did he see? agratah Agratah. Puratah. Na dadarsha. कं न ददर्श सिंहं न ददर्श कं न ददर्श सिंहं केसरिणं न ददर्श. अवगतं वा? अत्र अन्वयः प्रयत्नं कुर्वन्ति वा? राजा उत्तिष्ठ वत्स इति अमृतायमानं वचः निशम्य उत्थितं वचः निशम्य उत्थित सन् राजा जननीम् इव न स्वां जननीम् इव गां अग्रत न सिंहम् अग्रतः ददर्श. ओ प्रस्रविणीम् अस्ति. स्वां जननीमिव प्रस्रवणीं गां अग्रतः ददर्श न सिंहम्. सम्यक्. राजा वत्स उत्तिष्ठ इति उत्थितम् अमृतायमानं वचः निशम्य उत्थितः सन् अग्रतः स्वां जननीम् इव प्रस्रविणीं गां ददर्श सिंहं न. तत्र ददर्श एकवारमेव अस्ति खलु. So you have to put it in bracket because we are using सिंहं न इति अध्याहृतं खलु. अध्याहृतम्. अत्र वत्स उत्तिष्ठ इत्येवम् उत्पन्नं सुधासमानं वचनं श्रुत्वा ऊर्ध्वमुखः दिलीपः अग्रे स्वमातरम् इव स्नेहेन प्रवृत्त क्षीरधारां धेनुं नन्दिनीम् अपश्यत् न तु केसरिणं कुम्भोदरम् इति. अस्तु, अग्रे व्याकरणं पश्यामः. उत्तिष्ठ स्था धातु लोट् लकार. लोट् लकार प्रथम पुरुष एकवचन. तत्र उत् उपसर्गपूर्वक स्था धातुः लोट् मध्यम पुरुष एकवचनं. ष्ठा गतिनिवृत्तौ इति धातुः. तिष्ठतु प्रथमा will be तिष्ठतु. वत्स अकारान्त पुल्लिंग प्रथम संबोधन yes. संबोधन एकवचनम्. अमृतायमानम् अत्र नपुंसकलिङ्गम्
अकारान्त नपुंसकलिङ्ग अमृतायमान शब्दः द्वितीया अकारान्त विभक्ति पुल्लिङ्ग। एकवचनम् अकारान्त पुल्लिङ्गः नपुंसक द्वितीय नपुंसक नपुंसक ओके तत्र अमृतम् इव आचरति इति अमृतायमानम् इत्युक्ते ओके अमृतायते इति तत्र महोदय अत्र सानच् प्रत्यय नास्ति वा? शानज् अस्ति किल मान इति अस्ति किल तत्र क्यङ् इति प्रत्ययः आगच्छति नामधातुः इति तत्र नामपदेभ्यः धातूनां निर्माणं भवति अग्रे तस्य इतोपि उदाहरणं पश्यामः तत्र एतत् सूत्रमस्ति पाणिनीयसूत्रम् उपमानादाचारे इति तत्र पुत्रमिव आचरति पुत्रीयति छात्रं छात्रं पुत्रमिव छात्रेण सह पुत्रमिव व्यवहारं करोति इत्यर्थः पुत्रमिव आचरति पुत्रीयति प्रासादीयति कुड्ये सः लघुगृहे एव वसति किन्तु तत् प्रासादम् इव सः तस्य व्यवहारः भवति इति प्रासादीयति कुड्ये इति तादृशरीत्या अत्र अमृतायते अमृतम् इव आचरति अमृतायमानम् अमृतम् इव he feels actually Vatsa immediately whenever somebody addresses us with bit love immediately we are able to reciprocate no that is it astu tatra shanaj eva amrutaya tadanantaram shanaj pratyayah mana iti अग्रे वचः वचः सकारान्त नपुंसकलिङ्ग द्वितीया विभक्ति एकवचनम् अत्र भाषितं वचनं वचः इति अमरकोशे तत्र व्याहार उक्तिर्लपितं भाषितं वचनं वचः इति अमरकोशे अस्ति निशम्य अव्ययं नी उपसर्ग शम लप् ल्यप् सम्यक् तद् अव्ययमेव अग्रे उत्थितम् उत्थितम् द्वितीय उत्थित शब्द अकारान्त पुल्लिङ्गः द्वितीय एकवचनं नपुंसक ओके नपुंसकलिङ्ग सा धातु क्त प्रत्यय तदेव कृदन्त उत्तुपसर्ग उत्थितः महोदय उत् किमर्थम् because stha is become utthit right stha eva utthit उपसर्गः किल उत्थितम् उत्थितः इत्यस्ति न महोदय उपसर्गं नास्ति अत्र श्लोके अस्ति किल ओ उत्तिष्ठ आमाम् अवगतम् क्षम्यतां महोदय उत्थितः तत्र समानेव अकारान्त पुल्लिङ्ग एक न अत्र तु तस्य अस्ति ut plus ta pratyay only ta pratyay it should be pullinga right ta pratyay will be pullinga न अवयम् अस्ति न तत्र उत्थितः पुल्लिङ्ग शब्दं पुल्लिङ्ग अत्र राजा अस्ति किल तस्य राजा इत्यस्य विशेषणम् अस्ति किल राजा there are two words uttitah uttitam two words uttitam is
अत्र अपि उत्स्थाक्ता प्रत्यय उत्थितम् इत्यत्र किं भवति तत्र तस्य वचः इत्यस्य विशेषणं भवति किल निशम्य उत्थितं वचः निशम्य उत्थितं राजा उत्थितः अस्तु भिन्न भिन्न शब्दाः शब्दस्य विशेषणम् कालिदास अस्तु अत्र उत्थितः तत्र तत्रापि स्था धातुः उत् उपसर्गः कृदन्तः एव अग्रे सन् अस् धातु सत्री प्रत्यय सम्यक् तकारान्त पठन् इव तादृशरीत्या ददर्श लिट्लकार प्रथम पुरुष एकवचनं दृश् रैट् दृष्टात् तत्र दृशिर् प्रेक्षणे इति मूलधातुः तत्र ददर्श तस्य रूपाणि वक्तुं शक्यते वा किं महोदय ददर्श तस्य रूपाणि ददर्श ददृशतुः ददृशुः ददर्शिथ ददृशतुः ददृश तदनन्तरं ददर्श पुनः ददृशिव ददृशिम एवं महोदय गत ओके so this little akara सर्वे रूपं समान एव वा नास्ति मतलब तत्र that's why it is it has lost its importance nowadays, no? So but we must practice if we want to read kavyas, we must practice all the forms. If somebody is interested सन् तत्र प्रातिपदिकं सत् अस्ति वा सेव भवति सन् सत् भवति सत् तकारान्त अस्तु राजा नकारान्त पुल्लिंग प्रथम एकवचनं राजन् राजन् शब्दः जननी दीर्घइकारान्त स्त्रीलिंग द्वितीयवचनं द्वितीयपुरुष द्वितीय विभक्ति एकवचनं ईकारान्त स्त्रीलिङ्गः द्वितीय एकवचनं तत्र अमरकोशे किं वदति अमरकोशः जनयित्री प्रसूर्माता जननी इत्यागच्छति अग्रे स्वां तत्र स्व अकारान्त पुल्लिङ्गं षष्ठी पुल्लिङ्गं वा तत्र Jananim, the Visheshanam for Jananim, right? Swam Jananim. So it should be Strilingam. It should be Dvitiya Vibhakti Ekavachanam. Akaranta Strilingah, Dvitiya Ekavachanam. Gam. Gam. Swa, but Swa is for Raja, right? No. Swam Janani, own mother, like own mother, no? So Raja's own mother, right? Raja's own mother, but Swam Janani, own mother. Swam Jananim iti bhavati va? Own mother. Oh, so it is a Visheshanam for Janani. Janani. Yeah. Astu, astu.
Am Jananim Gam. Three should Gam be the is the same. Goshabda, Dvitiya Hmm. Vibhakti. Anantapura. तत्र ओकारान्तः स्त्रीलिङ्गः. Strilinga Shabda, Goshabda. तत्र अमरकोशः किं वदति? माहेयी सौरभेयी गौरुस्रा माता च शृङ्गिणी इति. अग्रे अग्रतः. Agrata means Yatra. what did you say? Avyayam. Purataha? Is that Purataha meaning? Pratha is Avayam. meaning, but it is avyayam. Avayam. तत्र किं भवति? तसिल् तत् अग्र Tadhitam. इति तस्य तसिल् तद्धितरूपं भवति. प्रस्रविणी. Agra is a dhatu, Mahodaya. Agra. हा. अस्तु. प्रस्रविणीं. दीर्घ इकारान्त स्त्रीलिंगम. Yeah, agra is a dhatu or is it a pratipadikam? You say agre also, no? So it's a noun form, I think. अग्र. But Taditanta will always happen with a Subantam, right? अग्रगण्यः. तदेव. Agraganya. प्रातिपदिकम्. It cannot be Dhatu. Prasravanim is Prasravini. Prasravani, Ikaranta Strilinga, Dvitiya Ekavachanam. Pra Upasarga. तत्र किम् इत्युक्ते प्रस्रवणं शीलम् अस्याः इति. प्र उपसर्गपूर्वक सृ इति. निनि इति प्रत्ययः. कृदन्तः. So it's like that Sruda is Sravati, right? Flowing. Sravati. What is this one? Sru plus Nini. What is that? निनि प्रत्ययः. Nini. Which makes it अस्तु. a noun. न right? सिंहं तु Sravanam. सर्वे जानन्ति, अतः अत्र न दत्तम्. अग्रे अलङ्कारं पश्यामः. अत्र अलङ्कारः किम् अस्ति इति वक्तुं शक्यते वा? Upama. उपमालङ्कारः. Uttishta, no. Uti. No. What is that? The mother and the cow. Uttita. Uttita word is repeating twice. Uttitam, uttitaha. Ekanuprasa. Ekanuprasaha. Upama is Shabda between the cow and his mother. Tatra iva asti. Swam Jananim is the Upamanaha. Gam is Upameyaha. Iva is Upama Vachakam. Upama Vachaka. And Dharma is I don't know. Is motherhood. What is common between mother and cow? Matrutvam. Matrutvam. That Love and affection. Affection. Affection flowing. Prasravanim. Okay. Prasravani. तत्र पूर्णोपमा इति अस्ति. तत्र It has all the उपमेयः गौः. उपमानं जननी. तत्र उपमावाचकः इव इति भवति. साधारणधर्मः इत्युक्ते प्रस्रवणम्. जननीम् इव गौः आचरति. अस्तु. अवगतं वा? छन्दः इत्युक्ते तत्र उपजातिः एव. इन्द्र उपेन्द्र उपेन्द्र इन्द्र इति. अग्रिमश्लोकं पश्यामः वा? समयः अस्ति वा? We can do quickly. Otherwise we can take it up next week.
We can You don't start have today, it? Mahodaya. We have time. Okay. 14 minutes at least we have. Oh, okay then, no problem. Tam vismitam dhenuruvacha sadho mayam mayodbhavya parikshitosi ऋषि प्रभावान् मयिनान्तकोऽपि प्रभुः प्रहर्तुं किमुतान्यहिंस्राः पुनरेकवारम् तं विस्मितं धेनुरुवाच साधो मायां मयोद्भाव्य परीक्षितोऽसि ऋषिप्रभावान् मयिनान्तकोऽपि प्रभुः प्रहर्तुं किमुतान्यहिंस्राः अत्र श्लोकम् एकवारं पठित्वा पदच्छेदं सन्धिः सर्वं करणीयम् का करोति अनिल महोदय भवान् एव करोतु महोदय तं विस्मितं धेनुरुवाच साधो मायां मयोद्भाव्य परीक्षितोऽसि ऋषिप्रभावान् मयिनान्तकोऽपि प्रभुः प्रवृत्तुं किमुतान्यहिंस्राः पुनरेकवारं तं विस्मितं धेनुरुवाच साधो मायां मयोद्भाव्य परीक्षितोऽसि ऋषिप्रभावान् मयिनान्तकोऽपि प्रभुः प्रहर्तुं किमुतान्यहिंस्राः तं विस्मितं धेनुः उवाच साधो मायां साधोः मायां मया उद्भाव्य परीक्षितः असि ऋषिप्रभावात् मयि न अन्तकः अपि प्रभुः प्रहर्तुं किमुत अन्यहिंसाः किम वदति किम उतानि अहिंस्राः न किमुत अन्यहिंस्राः एव ओके किमुत सः अन्यहिंस्राः सिंहः सा धेनुः वदति धेनुं दृष्ट्वा सः पुनः विस्मितः भवति किल राजा दिलीपः तदा धेनुः वदति हे साधो एतत् मया उद्भावितम् अहमेव एतां मायाम् अत्र स्थापितवती किमर्थम् इत्युक्ते भवतः परीक्षां करोमि इति कारणात् अत्र ऋषेः प्रभावः कीदृशः अस्ति वसिष्ठस्य इत्युक्ते अन्तकः अपि मां किमपि कर्तुं न शक्यते अन्तकः इत्युक्ते यमः यमधर्मराजः अपि मां किमपि कर्तुं न शक्यते तथा तादृश समये अन्यहिंस्राः सिंहादयः मां किं कर्तुं शक्यन्ते इत्युक्ते ऋषेः प्रभावः अत्यद्भुतम् अस्ति इति हे साधु इति सम्बोधनम् अस्ति तत्र अस्तु सन्धिः तं विस्मितम् अत्र अनुस्वार संधि विस्मितं धेनु अत्र अपि अनुस्वार संधि धेनुः उवाच विसर्गस्य रेफ उवाच साधो मायां मया अपि अत्र अपि अनुस्वार संधि मया उद्भाव्य अत्र गुणसन्धि परीक्षितो असि
अत्र विसर्गस्य ऊत्वम् अनन्तरं पूर्वरूपसन्धि. Then asi rishi prabhavat mai atra anunasika sandhi. Then na antaka atra savarna dirgha sandhi. Antaka api atra visargasya utvam anantaram purvarup sandhi. Prabhuhu prahartum atra visargasya upadmanya. प्रहर्तुम किमुत अत्र अनुस्वार संधि. किमुत अन्य अत्र सवर्ण दीर्घ संधि. किमुत अन्य हिंसा तत् तदेव. अस्तु अग्रे तत्र वाक्यविश्लेषणं तत्र विभक्तिः महोदय तो सामान्य अर्थ लिखितम् एकनिमिषम् अत्र स्लैड्स् गाट् एक्स्चेञ्ज्ड्. वाक्यविश्लेषणम् अत्र उवाच उवाच क्रियापदम् उवाच. अन्य कोऽपि नास्ति. धेनुः प्रथमा विभक्ति. धेनुः असि इत्यस्ति किल, तत् कुत्र आगच्छति? आमामां क्रियापदं महोदय. असि ओके. का उवाच. न प्रथमा. First of all, we have to do the classification. So धेनुः प्रथमा. परीक्षितः. अन्तकः. प्रभुः. साधु नास्ति. अत्र संबोधना अस्ति. साधु ओके. अन्य हिंस्राः. द्वितीया is tam. विस्मितं. मायां. तृतीया मया. प्रभावात्. No, that is panchami. Sorry. पंचमी ऋषि. तृतीया is षष्ठी अस्ति वा? प्रहर्तुं. प्रहर्तुं will be अव्ययम्, right? आमामाम्. उद्धाव्य is अव्ययम्. Maya is there, no? Maya is Tritiya. Maya is Tritiya. पंचमी अभवत्. षष्ठी अस्ति वा? षष्ठी नास्ति. सप्तमी अस्ति वा? आं महोदय. नहीं, ऋषिः प्रभावात्, that is षष्ठी, no? No, Panchami. No, that is Prabhavat is Panchami, I thought. Oh, that is a samasta padam actually. Prabhava. षष्ठी tatpursha. Okay. Saptami. Oh, Mai asti. अत्र पश्यन्तु, क्रियापदम् उवाच असि इति. प्रथमा विभक्त्यां धेनुः, परीक्षितः, अन्तकः, प्रभुः, अन्यहिंस्राः तत्सर्वम्. संबोधना विभक्त्यां साधो इति. तदनन्तरं द्वितीया विभक्त्यां किम् अस्ति? तं, विस्मितं, मायां. तृतीया विभक्त्यां मया इत्येव. पंचम्यां ऋषिप्रभावात्.
षष्ठी नास्ति सप्तमी मयि अव्ययम् इत्युक्ते उद्भाव्य न अपि प्रहर्तुं किमुत एतत् सर्वम् अव्ययपदानि भवन्ति इदानीं we'll go to the किमुत इत्युक्ते किं महोदय? किमुत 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 Is that like a special form or something? इत्युक्ते how I'll tell you. अत्र सामान्यार्थः वद तस्य कः अर्थः? नन्दिनी वदति अहं तव परीक्षां कृतवती कर्तुम् एव एतद् माया क्रियेट् कृतवती माया सिंहः रचितवती वसिष्ठस्य अनुग्रहेण मां यमः अपि हन्तुं न शक्यः तत् अन्य प्राणिनः किमुत इत्युक्ते तत्र किमुत इत्युक्ते एतत् when Yama himself cannot do anything, what about others? Nobody can do anything. कोऽपि किमपि कर्तुं न शक्यन्ते. अस्तु अत्र सिंहस्य अदर्शनेन आश्चर्यान्वितं राजानं नन्दिनी उक्तवती तव परीक्षार्थमेव मया मायासिंहः निर्मितः. वसिष्ठस्य अनुग्रहेण यमः अपि माम् आक्रान्तुं न शक्नोति. See the power of Vasishtha here. Even Yama cannot do anything if there is Vasishtha's grace. Really, what kind of rishi he should be, isn't it? Really great. So somebody was telling, no, this Ramayana, Rama and Sita go to Atri's ashrama. So this Anasuya gives Mother Sita some clothes, divine clothes she gives. So that's his approach is like, see, now this Anasuya, she has a lot of vairagya. But when the newly married Sita comes there, she doesn't feel, oh, she also should should behave like me. She is giving new clothes to her, new abhushanani, sarvam datva bhavati etat sarvam tesham dharanam kritva agacchatu aham drashtum ichchami. So that kind of affection she exhibits, even though she is not interested in all these ornaments or anything. She shows that kind of affection towards others. So that this is a different way of looking at Ramayana. He's a great scholar. He talks so beautifully. Somehow I'm not able to join his class actually. Astu. अत्र वसिष्ठस्य अनुग्रहेण यमः अपि माम् आक्रान्तुं न शक्नोति. कक्षा महोदय? One sir is there. Of course, he doesn't know this Zoom, Skype, anything he doesn't know. He will simply, if we go to him, he will keep on talking about Ramayana. He quotes from all the shlokas he knows by heart. He doesn't need any book at all. So whatever topic in Ramayana, whatever topic you take, he will start talking about it.
for minimum 10 minutes he will talk. Such a great scholar and different approach. Like these people, because of Kaikeyi, family is disturbed, no? So much of chaos happens. Then also, when they all go to visit Rama along with Bharata, nobody talks about, oh, Kaika, you have done like this. We don't need you. You stay out. We don't want to travel with you. Nothing. All these queens, they travel together in the same chariot. That kind of acceptance, that is family. So that's what he says. So Ramayana, Valmiki gives a lot of importance to family values. Very beautiful. Every Astu. dharma is exhibited. Yes. Astu, Akanksha Kramena Anvayah Pratipadarthah Tatra. Uvacha, ka uvacha, dhenu uvacha. Or maybe we should start with Sambodhana, Sadho. No. You have to start from Kriya Padam only. Okay. Dhenuhu uvacha. Kam Kaha uvacha. uvacha. Tam uvacha. Kam uvacha, right? Kam eva. Kam Whom did uvacha. she address? Tam uvacha. Tam uvacha. Tam uvacha. Kidrishaham tam. Vismitam tam. Kaha uvacha. Kaha. The entire thing should be told. Kim iti uvacha. So how did she address him? So then the whole thing should come Sadho Mayam. Sadho iti uvacha. Okay. Sadho iti uvacha. Tadanantaram Parikshitaha asi ityasti kila. So all that will come in Kim iti uvacha. No. Parikshitaha asi tadeva. Okay. So the question for that By is whom? By whom? By whom is he tested? No. So For how does the Parikshita question asi, it is Kim iti uvacha. Is it? Kim iti uvacha sadho iti. Abhavat kila. Tadanantaram tatra. So then asi should be a next Kriya. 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 Okay. So how do you ask for like Parikshita? How does the question come? Kaha asi. Kaha asi Parikshitah asi. Kaha asi. Tvam asi. Kidrishah tvam Parikshitah asi. I think so. And then Udbhavya. So that is left, right? He is Katham Katham nasti. Katham Parikshitah. Who tested him? Katham or Denuhu. Kim Krutva also we can say. Probably. Kim krutva parikshitah. Mayam Udbhavya. Udbhavya ityukte srištva. That is will be Kam Udbhavya, right? Kam Udbhavya, then Mayam Udbhavya. Kaya Udbhavya, Maya Udbhavya. Okay. Tatra prabhuhu ityasti kila. Tatra Antakaha.
पश्यामः वा? अत्र उवाच इति प्रथमम् अवदत्। का उवाच? धेनुः उवाच। तत्र कम् उवाच? धेनुः दिलीपं तं दिलीपम् उवाच। कीदृशं दिलीपम् उवाच? विस्मितम्, आश्चर्यचकितः सः तम् आश्चर्यान्वितं तं दिलीपं धेनुः उवाच। अवगतं वा? अग्रे किम् इति उवाच? साधो, हे सज्जन, साधो इति आश्चर्यान्वितं दिलीपं नन्दिनी उवाच। अग्रे तत्र परीक्षितः असि इत्येव स्वीकुर्मः। असि इत्यपि स्वीकृत्वा तदपि तस्यापि पुनः प्रश्नं कृत्वा कर्तुं शक्यते। इदानीं परीक्षितः असि इत्येव स्वीकुर्मः। तत्र कया परीक्षितः? मया इत्युक्ते नन्दिन्या परीक्षितः। किं कृत्वा परीक्षितः? उद्भाव्य। तत्र काम् उद्भाव्य? मायाम्। अवगतं किल? So we have covered all the words of the prathama sentence, right? इदानीं प्रभुः न असि, तत्र न समर्थः इति। तत्र कः न प्रभुः? अन्तकः अपि न then it should be प्रभुः। asti, no? Not asi. अस्ति, तत्र अस्ति एव, तद् टङ्कणदोषः। यमः अपि किमपि कर्तुं न शक्यते इत्यर्थः। यमः अपि न प्रभुः, न समर्थः। किं कर्तुं न प्रभुः यमः? प्रहर्तुं। सम्यक्। इत्युक्ते आक्रमणं कर्तुं न समर्थः। कुत्र प्रहर्तुं? मयि अन्तकः अपि प्रहर्तुं न प्रभुः, न शक्यः। तत्र कस्मात् नन्दिन्या कस्मात् न प्रभुः इत्युक्ते ऋषिप्रभावात्, वसिष्ठस्य तपोबलात्। तत्र किमुत इत्युक्ते तत्र निश्चयेन न समर्थः। महोदय अत्र कस्मात् मयि कुत्र प्रहर्तुम् अहं न अवगतं। किमर्थं कुत्र प्रहर्तुं मयि? that is because it is in saptami, no? Can we say kasyam prahartu? Kasyam. Then the answer cannot be mayi. Tadeva. Mayi saptami, no? Why is it saptami is what I'm wondering. What is the saptami vibhakti for aham shabda? Atra ke na samarthaha ityukte anyahimsraha. When Yama himself is unable to do anything, then what about the other simha and other animals? I think the mayi is actually referring to the Rishi's prabhava. Rishi's prabhava is in me, therefore even Yama can't touch me. Rather than prahartum. I feel mayi fits in more. Mayi prahartum na shakyah eva. Mayi prahartum, is it grammatically correct? Mam prahartum it should be, no? No, tatra
व्याकरणम् अग्रे पश्यामः। ओके। अन्वयः वक्तुं शक्यते वा? Read from the book. धेनुः वदति वदति अहं उवाच उवाच उवाच। उवाच अच्छा अन्वय ओके सॉरी धेनुः तं विस्मितम् उवाच यत् हे साधो मया मायाम् उद्भाव्य परीक्षितः असि। ऋषि प्रभावात् मयि न अन्तक अपि प्रहर्तुं प्रभुः अन्तकः अपि मयि अपि प्रहर्तुं न प्रभुः इति। किमुत अन्यहिंसः। अत्र सिंहस्य दर्शनेन विस्मयान्वितं दिलीपं नन्दिनी वदति, हे सज्जन, मया मायाशक्तिं कल्पयित्वा भवान् विमृष्टः। वसिष्ठस्य तपोबलात् यमः अपि मयि आक्रमणं कर्तुं न समर्थः। एवं सति सिंहादयः प्राणिनः कथं वा मयि आक्रमणं कर्तुं शक्नुयुः इति। अग्रे व्याकरणांशाः। विस्मितं तं विस्मितं द्वयोरपि कारान्त पुल्लिंग द्वितीय एकवचनम् धेनुः उकारान्त स्त्रीलिङ्गः प्रथमा एकवचनम्। एकनिमिषम्, अत्र वि उपसर्गपूर्वक स्मि इति भवति कृदन्तः प्रत्ययः। साधो धेनुः सर्वे जानन्ति किल, अतः न स्वीकृतं। ओके साधो इज साधु उकारान्त पुल्लिङ्गः संबोधन प्रथमा एकवचनम्। मायाम् आकारान्त स्त्रीलिङ्ग द्वितीय एकवचनम्। मया मया अस्मत् शब्द स्त्रीलिङ्ग तृतीय एकवचनम्। उद्भाव्य भवति अव्ययम् उत् उपसर्गात् भाव लप्। तत्र ल्यबन्ताव्ययं भवति। तत् उत् उपसर्गधातुः णिच् प्रत्ययः आगच्छति, तदनन्तरं ल्यप् ल्यबन्तः। उद्भवति उद्भावयति इति रूपाणि भवन्ति। परीक्षितः Is it ta pratyaya? परि प्लस इक्ष प्लस त प्रत्यय। सम्यक्। तत्र अकारान्तः पुल्लिङ्गः। परि उपसर्गपूर्वक ईक्ष धातुः प्रत्ययः कृदन्तः। असि अस् धातु मध्यम पुरुष एकवचनं लट् लकारः लट् लकार। अस्ति स्तः सन्ति असि। तत्र ऋषि प्रभावात् अकारान्त पुल्लिङ्ग पंचमी एकवचनं। पंचमी एकवचनम्। अत्र समासः अस्ति वा? ऋषेः प्रभाव ऋषेः प्रभावः तस्मात् षष्ठी तत्पुरुष।
हाँ, षष्ठी तत्पुरुषः। अग्रे अन्तकः। अकारान्त पुल्लिङ्ग प्रथम एकवचने। कालोदण्डधरः श्राद्धदेवो वैवस्वतः अन्तकः इति अमरकोशे आगच्छति। अग्रे अपि अपि अव्ययमेव। अस्तु। प्रभुः। उकारान्त पुल्लिङ्ग प्रथम एकवचने। प्रहर्तुम्। अव्ययम् तुमुन् प्रत्यय प्र प्लस अर्थ प्लस तुम हर प्लस तुम धातुः ह्रू धातु। हृहरणे तत्र तुमुन् प्रत्ययः आगच्छति, अव्ययमेव। तत्र किमुत अव्ययम् तत्र अव्ययद्वयम् अस्ति। इत्युक्ते किम् उत तत्र किम् इत्युक्ते अव्ययसमुदायः इति वदामः। तत्र उत इत्युक्ते महोदय, उत इत्युक्ते अथवा इत्यर्थे आगच्छति उत इत्युक्ते। अत्र हियर् इट् इस् किम् उत इति एकमेव पदमस्ति किल। अन्यहिंस्राः। अकारान्त पुल्लिङ्ग प्रथम बहुवचनम्। सम्यक्। तत्र समासः अस्ति वा? आं महोदय। अत्र अन्ये हिंस्राः। अन्ये हिंस्राः इति समासः। इत्युक्ते कीदृशः समासः? कर्मधारय। कर्मधारय। तत्र हिंसाम् उपमानपूर्वपद कर्मधारय। तत्र हिंसां कुर्वन्ति इति हिंस्राः कृदन्तः। तत् अस्तु। अलङ्कारः not upamana, it is Why it is visheshana. upamana? Why there is no comparison? न It is visheshana, it is not upamana. विशेषण। विशेषण मम मस्तिष्के विशेषण अस्ति, मुखे उपमान अस्ति। ऋषि प्रभाव, ऋषेः प्रभाव, षष्ठी तत्पुरुष। महोदय अत्र उवाच शब्द अपि अस्ति, रैट्? तत्र वच धातो इस् इट् लिट् लकार? आम्, लिट् एव। लिट्, ओके। Is antakah also upapada samasa? Antam karoti? तद् दृष्ट्वा वदामि। प्रायः नास्ति, अहं न जानामि, दृष्ट्वा वदामि। तत्र अलङ्कारः इति अधिकं किमपि नास्ति। छन्दः अपि उपजातिः एव। इन्द्रेन्द्र उपेन्द्र उपेन्द्र इति। छेकानुप्रास अस्ति महोदय। छेक अस्ति वा? माया मयो। मया, मायां मया, मयि। मयि। छेकान् अत्र तो तृतीय वारम् अस्ति, तो अनुप्रास अलङ्कार। न दट् वाट् इस् वृत्त्यनुप्रासः। वृत्त्यनुप्रासः। अस्तु। अस्तु, समापयामः वा? महोदय। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। अस्तु। धन्यवादः महोदय, शुभदिनं।